बृहदारण्यके षष्ठे अध्याये एकः वृत्तान्तः वर्तते। याज्ञवल्क्यस्य द्वे भार्ये बभूवुः मैत्रेयी कात्यायनी चेति। तयोर्ह मैत्रेयी ब्रह्मवादिनी बभूव। स्त्री प्रज्ञैव तर्हि कात्यायनी ब्रह्मवादिनी भिन्ना स्त्री प्रज्ञा। सामान्यतः स्त्रीणां यादृशी प्रज्ञा तादृशी प्रज्ञा तस्याः आसीत्, तस्याः कात्यायन्याः आसीत्। अतः याज्ञवल्क्यः अत्रि उद्वृत्तम् उपाकरिष्यन् अन्यद्वृत्तम् उपाकरिष्यन् मैत्रेयीति होवाच। याज्ञवल्क्यः प्रवर्जिष्यन् वा अरे अहमस्मि, अहमस्मात् स्थानात् अस्मि। हन्तते अनया कात्यायन्या अन्तं करवाणि इति। अहम् इदानीं गच्छन् अस्मि, प्रवर्जनं करोमि, तव कात्यायन्या सह अन्तं करवाणि। अन्तं नाम दायविभागम्। मम स्वं यद्यदस्ति विभागं करिष्यामि। अनया कात्यायन्या अन्तं करवाणि इति सा उक्तवती। सा होवाच मैत्रेयी, यन्नु मयि इयं भगोः नाम भगवन् इत्यर्थः। सर्वा पृथिवी वित्तेन पूर्णा स्यात्, कथं तेन अमृता स्याम् इति स्याम् नु अहं तेन अमृता आहो नेति नेति होवाच याज्ञवल्क्यः। तत्र अहम् अमृतः यदि भविष्यामि वित्तेन तर्हि भवान् ददातु इति उक्तवती। याज्ञवल्क्यः उक्तवान् नेति नेति। यथैव उपकरणवता जीवितं तथैव ते जीवितं स्यात्। उपकरणवता पुरुषेण जीवितं भवति किल। इदानीम् अस्माकम् उपकरणवत्वेन जीवनं वर्तते। गृहमस्ति, तत्र किमस्ति, अत्र पाकशाला वर्तते, पाकसामग्री वर्तते, पाकार्थं वस्तूनि सन्ति, जीवनं वर्तते। तथैव जीवनं भविष्यति इत्युक्तवान्। अमृतत्वस्य तु नाशास्ति वित्तेन। अमृतत्वस्य वित्तेन आशा न कर्तव्या। सा होवाच मैत्रेयी, येनाहं नामृता स्याम् किमहं तेन कुर्याम्। येन धनेन अमृता न भविष्यामि, अहं तेन किं करिष्यामि। यदेव भगवान् वेत्थ तदेव मे ब्रूहि इति। स होवाच याज्ञवल्क्यः इति। भगवान् यद् जानाति तदेव मे ब्रूहि। यदेव भगवन् वेत्थ इति स्यात्। भगवन् यदेव वेत्थ तदेव मे ब्रूहि। स होवाच याज्ञवल्क्यः, प्रिया खलु नो भवति सती प्रियम् अवधृत त्वं मम प्रियासि, अतः मम प्रियमेव उक्तवती। हन्तु तर्हि भवती ते एतं व्याख्यास्यामि तम्। याचक्षाणस्य तु मे निदिध्यास्व इति। अहं व्याख्यानं करिष्यामि, त्वं सावधानं शृणु इति याज्ञवल्क्यः उक्तवान्। स होवाच, नवारे प्रवृत्तिः कामाय प्रतिप्रियो भवति, आत्मनस्तु कामाय प्रतिप्रियो भवति। नवा अरे जायायाः कामाय जाया प्रिया भवति, आत्मनस्तु कामाय जाया प्रिया भवति। नवा अरे पुत्राणां कामाय पुत्रा प्रिया भवन्ति, आत्मनस्तु कामाय इति तत्र स्थाने वित्तस्य कामाय, पशूनां कामाय, भूतानां कामाय, सर्वस्य कामाय इति सर्वम् उक्तवती। सर्वम् उक्त्वा आत्मावारे सर्वम् उक्त्वा आत्मावारे द्रष्टव्यः, श्रोतव्यो, मन्तव्यः, निदिध्यास्तव्यः,
मैत्रेयी आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाते सर्वं विदितम् ब्रह्मत्वं परादात् योऽन्यत्र आत्मनः ब्रह्मवेद क्षत्रं परादात् योऽन्यत्र आत्मनः क्षत्रं वेद इति इदं सर्वं वेद अयमात्मा इति उक्तवान्। तदनन्तरं स यथा दुन्दुभे हन्यमानस्ति इत्यारभ्य पूर्वोक्तमेव ब्रह्मणः व्यापकत्वम् उक्तवान्। स यथा सैन्धवघनः अनन्तर अबाह्यः कृत्स्नः रसघन एव इत्यारभ्य तत्र किं भवति ज्ञानस्वरूपत्वं ब्रह्मणः उत्पादितवान्। तत्र सुखप्रकाशिकायां कृत्स्नः रसघन एव कृत्स्नः प्रज्ञानघन एव इत्यत्र कथं व्याख्यानं कर्तव्यमिति अनन्तरः अबाह्यः इत्यत्र कथं विवरणं कर्तव्यं जिज्ञासादिना सुखप्रकाशिकायां वर्तते। तत्र नञ्द्वयं कुतः उक्तमस्ति। एवं सर्वं उक्त्वा एतावदेव खलु अरे अमृतत्वमिति उक्त्वा याज्ञवल्क्यः विजहार इत्युक्तवान्। अन्ते विज्ञातारमनेकेन विजानीयादित्यस्ति। चतुर्थप्रपाठकेऽपि अयमेव विषयः किञ्चित् भेदेन वर्तते। इयमस्ति स्थितिः। अत्र एवं वृत्तान्ते उपनिषदि श्रूयमाणे सति तदनुसारेण सूत्रकारः विचारं स्थापयति वाक्यान्वयात् इति। अस्मिन् अत्र अधिकरणे अपि सांख्य तन्त्रसिद्ध पुरुषतत्व आवेदनपरं वाक्यं क्वचित् दृश्यते इति तदतिरिक्तः ईश्वरो नाम न कश्चित् सम्भवति इति आशङ्क्य निराकरोति सूत्रकारः। कापिलतन्त्रसिद्धः कश्चित् पुरुषः कापिलविलक्षणः पुरुषः तत्पुरुष आवेदकं वाक्यं क्वचित् दृश्यते। अतः तदतिरिक्तः ईश्वरः नाङ्गीकर्तव्यः इति शङ्का क्रियते। अयम् आशयः कुत्रचित् उपनिषदि कारणप्रकरणे कापिलतन्त्रसिद्ध पुरुषतत्त्वमेव प्रतिपाद्यते। तदतिरिक्तं नास्तीति यदि ज्ञायते तर्हि ब्रह्मणः एव जगत्कारणत्वं ब्रह्मभिन्नस्य जगत्कारणत्वं नास्ति इति अंशः तत्र बाधितो भविष्यति। ब्रह्मभिन्नमपि जगत्कारणं भवितुमर्हति। जगत्कारणं ब्रह्मैव ब्रह्मभिन्नमपि जगत्कारणं भवितुमर्हति इति ब्रह्मभिन्नस्य जगत्कारणत्वशङ्का निवृत्तिः अत्र अधिकरणे क्रियते। जगत्कारणत्व अयोगव्यवच्छेदः प्रथमपादे कृतः। परस्मिन् पादत्रये ब्रह्मभिन्नस्य जगत्कारणत्वाभावः कृतः उक्तः इति स्थितिः। ब्रह्मभिन्नमपि किञ्चित् जगत्कारणं भवितुमर्हति इति स्थितिः। अत्र पूर्वाधिकरणेन सङ्गतिः एवं कर्मशब्दस्य क्रियते इति व्युत्पत्त्या प्रकरणं ब्रह्मपरम् इत्युक्तं भवता। अत्र तु कर्मफलभूतभोक्तृत्वं श्रूयते इति कृत्वा तथा
वक्तुं न शक्यते। तत्र तु कर्मपदस्य क्रियते इति व्युत्पत्त्या तत्र जगत्परत्वम् उक्तम्। अत्र तु तथा व्युत्पत्तिः कर्तुं न शक्यते, यथा कर्मफल भोक्तृत्वमेव श्रूयते। इदञ्च भोक्तृत्वं तन्त्रसिद्धपुरुषे एव सम्भवति, ते एव पुरुषोऽस्ति भोक्तृभावादिति वदन्ति। अतः तन्त्रसिद्धः पुरुष एव अत्र वक्तव्यः इति शङ्कया सङ्गतिः। अत्रापि इति अभिशब्देन पूर्वाधिकरणे यथा निरीश्वरसाङ्ख्य निराकरणं कृतम्, अत्रापि निरीश्वरसाङ्ख्य निरास एव क्रियते। निरीश्वरसाङ्ख्यः एव प्रत्यवस्थानं करोति, निरीश्वरसाङ्ख्य निराकरणमेव क्रियते इति सूचितं वर्तते। अनन्तराधिकरणं प्रकृत्यधिकरणं, तस्मिन् अधिकरणे सेश्वरसाङ्ख्य निरासः क्रियते। सा भिदा प्रतिपादनीया इति तदर्थमपि अत्रापि अपिशब्दः स्वारसिकः वर्तते इति स्थितिः। कर्मफलभोक्तृत्व कंठोक्ति मुमुक्षोपास्यत्वादि ब्रह्मलिंगवद् वाक्यं विषयः इति लिखितमस्ति श्रुतप्रकाशिकायां। पश्यतु, कर्मफलभोक्तृत्व कंठोक्ति, कर्मफलभोक्तृत्वं कंठोक्तिः यत्र वर्तते, कंठोक्त्या कर्मफलभोक्तृत्वं यत्र वर्तते, मुमुक्षूपास्यत्वं यत्र वर्तते, अन्यान्यपि लिंगानि, अन्यानि लिंगानि यत्र वर्तन्ते तादृशवाक्यं विषयः। एवमाचयः कर्मफलभोक्तृत्वं कर्मफल कंठोक्ति पंक्तिरस्ति किल श्रुतप्रकाशिका दर्शिता। कर्मफलभोक्तृत्व कंठोक्ति मुमुक्षूपास्यत्वादि ब्रह्मलिंगवत् अस्ति किल। कर्मफलभोक्तृत्व कंठोक्तिः वर्तते, मुमुक्षूपास्यत्वादि ब्रह्मलिंगमपि वर्तते। जगत्कारणत्वम्, आदिशब्देन जगत्कारणत्वम् अपि वक्तुं शक्यते। आत्मनि खलु अरे दृष्टे श्रुते सर्वं, तत्र जगत्कारणत्वमपि ज्ञायते किल, ज्ञायते किल। अतः तादृशं सर्वं वाक्यं प्रकरणस्थम् अत्र स्वीक्रियते। न वा अरे पत्युः कामाय पतिः प्रियो भवति, आत्मनस्तु कामाय पतिः प्रियो भवति इत्यारभ्य न वा अरे सर्वस्य कामाय सर्वं प्रियं भवति, आत्मनस्तु कामाय सर्वं प्रियं भवति इति उक्त्वा आत्मा वा अरे द्रष्टव्य श्रोतव्यो मंतव्यो निधिध्यासितव्यः। मैत्रेयी आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाते इदं सर्वं विदितम् इत्युक्तवान् याज्ञवल्क्यः। अस्य वाक्यस्य सिद्धान्तरीत्या अर्थः अन्यः, पूर्वपक्षरीत्या अर्थः अन्यः। तत्र वदति पूर्वपक्षरीत्या अर्थवर्णनम् एवं कर्तव्यम् इति। अरे मैत्रेयी, पत्युः कामाय पतिः प्रियः न भवति। पत्युः कामाय पत्युः इष्टं पूरयितुं पतिः प्रियः न भवति। पतिः प्रियः कं प्रति व्यक्तिविशेषं प्रति, जायां प्रति। जायां प्रति
पतिः प्रियः भवति। पत्युः कामाय पतिः जायां प्रति प्रियः न भवति। आत्मनस्तु कामाय पतिः प्रियो भवति। पतिर्नाम चेतनः, संसारिकश्च शरीर विशेष विशिष्टः चेतनः। तस्य इष्टं पूरयितुं सः स्वजायां प्रति प्रियः न भवति, परन्तु आत्मनः इष्टं पूरयितुं पतिः जायां प्रति प्रियः भवति। एवमेव नवावारे अत्र एवं जायायाः इत्यस्ति। जाया पुत्र वित्त पशु पर्यन्तम् उक्त्वा नवारे सर्वस्य कामाय इत्युक्तम्। ज्ञातं वा? तत्र आत्मशब्देन पूर्वपक्षी वदति जीवात्मस्वरूपमुच्यते। जीवात्मस्वरूपमुच्यते। जीवात्मनः तत्र कामाय इष्टं पूरयितुं पतिप्रियो भवति इति। सिद्धान्ती वदति आत्मशब्देन परमात्मा, परमात्मनः इष्टसम्पत्तये, परमात्मनः इष्टसम्पत्तये नाम परमात्मनः यः तत्र इष्टसम्पत्तये इत्येव सिद्धान्तेऽपि अर्थः। कामः इष्टं, कामाय इष्टसम्पत्त्यर्थं पतिप्रियो भवति। आत्मा परमात्मा, परमात्मनः यत् इष्टम्, इष्टम् इत्यनेन तत्र एवम् अर्थवर्णनं कर्तुं शक्यते। परमात्मनः सङ्कल्पः, परमात्मनः सङ्कल्पार्थम् अथवा परमात्मनः प्रीत्यर्थम् अयं पतिः जायायाः प्रियो भवति। पुत्रः पितुः प्रियः भवति। एवम् अर्थवर्णनं क्रियते। सिद्धान्ते इतोपि स्पष्टतया उपनिषद्भाष्यकारेण अर्थवर्णनं कृतमस्ति। कामाय इत्यत्र कामशब्दस्य सङ्कल्पः इत्यर्थः। क्रियार्थो उपपदस्य कर्मणि स्थानिनः इति सूत्रम्। क्रियार्थ उपपदस्य कर्मणि स्थानिनः इति। स्थानिशब्दस्य अप्रयुज्यमानः इत्यर्थः। येधान् आहर्तुं व्रजति येधेभ्यो व्रजति। येधान् आहर्तुं व्रजति येधेभ्यो व्रजति। व्रजनस्य कर्म किं भवति? आहरणम्। आहरणं तद् अप्रयुक्तं वर्तते। अप्रयुक्तं वर्तते। अत्र येधान् आहर्तुं व्रजति इति प्रयुक्तं वा? येधेभ्यो व्रजति इत्येव प्रयुक्तं। तद्वत् अत्र कामं सङ्कल्पं सफलीकर्तुं भगवतः आत्मनः कामं सङ्कल्पं सफलीकर्तुं प्रियो भवति, प्रियाः भवन्ति। अत्र सफलीकर्तुम् इति वर्तते किल? तस्य च स्थानिनः अप्रयुज्यमानस्य स्वार्थनिष्ठ कर्मत्वे विवक्षिते। तत्र क्रियार्थोपदः यः तुमन्नन्तो धातुः, क्रियार्थ उपपदः यः तुमन्नन्तो धातुः आहर्तुम्, अत्र सफलीकर्तुम् इति तुमन् तुमन् प्रत्ययः। तुमन्नन्तो धातुः तस्य च स्थानिनः अप्रयुज्यमानस्य स्वार्थनिष्ठकर्मत्वे
विवक्षिते तत्र तद्वाचकपदार्थ नाम एधवाचकपदार्थ चतुर्थी भवति, कामवाचकपदार्थ चतुर्थी भवति। इति तत्र सिद्धान्तरीतिः वर्तते। अत्र संशयः क्रियते, द्रष्टव्यतया उपदिश्यमानः तन्त्रसिद्धः परमपुरुषः एव अथवा सर्वज्ञ सत्यसङ्कल्पः सर्वेश्वरः इति। सर्वज्ञः सत्यसङ्कल्पः सर्वेश्वरः इति कथनेन नवारे पत्युक्कामाय पतिः प्रियो भवति इत्यत्र भगवतः सङ्कल्पं सफलीकर्तुमेव इति उक्तं किल। सत्यसङ्कल्पत्वं किल अस्मिन् वाक्ये प्रतिपादितं, तत् सूच्यते सत्यसङ्कल्पशब्देन। सर्वेश्वरः सर्वज्ञः इति पदद्वयेन तस्य सर्वेश्वरः इति शब्देन आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाते सर्वं विदितम् इत्यंशः सूचितः। तस्य सर्वव्यापकत्वम् उक्तम्। अन्तर्यामित्वेन किल तस्य ईश्वरत्वम् अन्तर्यामित्वं स्वीक्रियते चेदेव एकविज्ञानेन सर्वविज्ञानं प्रतिपादयितुं शक्यते। ज्ञातं वा? अतः सर्वेश्वरः इति शब्दः प्रयुक्तः। सर्वज्ञः इति तु उपपादकं पदम्। सर्वज्ञत्वाभावे इदं द्वयमपि न भवति। किं युक्तं? पुरुषः इति तन्त्रसिद्धः पुरुष इति युक्तं। कुतः? आदिमध्यावसानेषु पुरुषस्यैव प्रतीतेः। तन्त्रसिद्धः पुरुषः एव आदौ मध्ये अवसाने च प्रतीयते। उपक्रमे तावत् पति जाया पुत्र वित्त पश्वादि प्रियत्वयोगात् एवं पंक्तिरस्ति। पति जाया पुत्र वित्त पश्वादि प्रियत्वम्, पश्वादीनां प्रियत्वम् उक्तम्। प्रियत्वं किं निरूपितं भवितुमर्हति? जीवात्मा निरूपितं किल भवितुमर्हति। जीवात्मनः परस्परं प्रियाः भवन्ति। वित्तमपि तथैव। वित्तमपि प्रियं जीवात्मनः एव भवति। अत्र नवारे वित्तस्य कामाय वित्तं प्रियं भवति, आत्मनस्तु कामाय इत्युक्तौ। वित्तस्य कामः भवति वा? वित्तस्य इष्टनिवृत्तये, वित्तस्य इष्टनिवृत्तये इति कथं वक्तुं शक्यते? वित्तम् अचेतनं किल, तस्य किम् इष्टं भविष्यति इति प्रश्नः भवति वा न वा? इति प्रश्नः भवति वा न वा? तर्हि कथम् अन्वयः इति चेत् पूर्वपक्षीरीत्या अन्वयः एवम् उच्यते, वित्तस्य इष्टं यथा अप्रसिद्धम् अतः तस्य इष्टनिवृत्तये वित्तं तु प्रियं न भवति। अत एव आत्मनस्तु कामाय वित्तं प्रियं भवति। इतोपि वदामः, कैमुतिकन्यायः। अप्रसिद्धस्य वित्तादेः इष्टं न सम्भवति। इष्टादीनां पुनः वदामि, इष्टादिप्रसक्तिशून्यस्य वित्तादेः विषये यथा वा जीवात्मनः इष्टनिवृत्तये वित्तादेः तत्र प्रियत्वं वक्तव्यं भवति, तद्वत् इष्टप्रसक्तिमति जायादावपि पत्यादावपि प्रियत्वम् आत्मद्वारा एव वक्तव्यम्। वित्तादिस्थले तु तस्य इष्टनिवृत्तये, इष्टं नाम सुखं, तस्य सुखस्य निर्वृत्तये वित्तस्य सुखं यद्भवति तस्य निर्वृत्तये, तस्य सम्पादनार्थं
तत्र वित्तं सुखं भवति सर्वथा वक्तुं वित्तं प्रियं भवति इति सर्वथा वक्तुं न शक्यते, सर्वथा वक्तुं न शक्यते। तद्वदेव तत्र या गतिः सैव गतिः चेतनविषयेपि वक्तव्या। ज्ञातं वा? तत्र नवारे पत्युकामाय पतिः प्रियो भवति इति कस्य प्रियः भवति? पतिः इत्युक्तौ ससम्बन्धिशब्दः कः भवति? जाया। अस्तु, जायायाः प्रियः भवति। सापि पुरुषः एव किल? तर्हि आत्मनः इदानीं प्रियत्वं किन्निष्ठं विचार्यते? पतिनिष्ठं किल? पतिः इच्छति, पतिः एवम् इच्छति, अहम् इच्छामि, अतः मम जाया मम सुखार्थं भवतु, अहं जायायाः प्रियो भविष्यामि, मम सुखसम्पत्त्यर्थं जायां प्रति अहं प्रियस्याम्। जाया एवं अथवा एवं पुनः वदामि, मम सुखसम्पत्त्यर्थम् अथवा एवं चिन्तिताम्, इच्छा इति मास्तु, पत्युः सुखसम्पत्त्यर्थं जायां प्रति पतिः प्रियः न भवति। आत्मनस्तु कामाय इत्यस्ति, आत्मनः सुखसम्पत्त्यर्थम्। अस्तु, आत्मा तु पुरुषः, पुरुषस्वरूपं, पतिः अपि पुरुषः एव किल? अदेव आरम्भे उक्तं, पतिशब्दस्य शरीरविशिष्टचेतनः अर्थः, आत्मशब्दस्य शुद्धस्वरूपम् अर्थः, शुद्धस्वरूपम् अर्थः। तस्य इष्टनिर्वृत्तये, तस्य इष्टं पूरयितुं तत्र पतिप्रियो भवति। इदानीं तु प्रतिसम्बन्धी पदार्थः पदार्थः इति भवति। जायायाः इष्टनिर्वृत्त्यर्थम् अयं प्रियो भवति चेत् आत्मनः इति पदं जायायाः इष्टनिर्वृत्त्यर्थमस्ति। पत्युः इष्टनिर्वृत्त्यर्थं पतिः जायां प्रति प्रियः न भवति। आत्मनः जीवात्मस्वरूपस्य इष्टनिर्वृत्त्यर्थम्। तत्र तु प्रश्नः भवति, आत्मशब्देन किं विवक्ष्यते? आत्मा नाम जाया, आत्मशब्दः स्ववाची, पूर्वपक्षे आत्मशब्दः स्ववाची इति वर्णनं कुर्वन्ति, तथा पूर्वपक्षिणः अभिप्रायः नास्ति। तथा उच्यते चेत् पूर्वपक्षेपि लाभः नास्ति। पूर्वपक्षिणः अभिप्रायः तन्त्रसिद्धः आत्मा अत्र उच्यते इति। आत्मा वा ये द्रष्टव्य श्रोतव्यो मन्तव्य इत्यत्र आत्मशब्देन तन्त्रसिद्धः चैतन्यमात्रवपुः आत्मा उच्यते किल? स एव आत्मा आत्मनस्तु कामाय इत्यत्र वक्तव्यः पूर्वपक्षे। तर्हि आत्मशब्दः स्ववाची इति कथने तस्यापि कोऽपि लाभः नास्ति किल? आपात्तः एवं वक्तुं शक्यते, पत्युः कामाय, पत्युः इष्टसम्पत्त्यर्थं जायां प्रति पतिः प्रियः न भवति, आत्मनस्तु कामाय जायायाः इष्टनिर्वृत्त्यर्थं पतिप्रियो भवति, जायां प्रति पतिप्रियो भवति इति अर्थवर्णने लौकिकस्वारस्यं वर्तते। परन्तु तथा तु तत्र पूर्वपक्षिणा विवक्षितुं न शक्यते, लाभः कोऽपि नास्ति। तन्मध्ये आत्मनः शुद्धात्मनोपि इष्टं किञ्चित् भवति वा? तन्मध्ये इष्टं कुतः न भवति? यन्निर्वृत्त्यर्थं पतिः केवलभोक्ता, तस्य कुतः नास्ति? पुरुषोऽस्ति भोक्तृभावात् इत्युच्यते किल? सति सपुरुषः जाया एव भवति, सपुरुषः पतिरेव भवति। तथा पृष्टव्यम्। पतिः आत्मा, भवतः प्रश्नः समीचीनः। यदि भोक्तृत्वम् उच्यते स एव पतिः, तथा नास्ति। तत्र पतिशब्देन शरीरविशिष्टः
तत्र किं भवति चैतन्यस्वरूपम् अतिरिक्तम् उच्यते शुद्धचैतन्यस्वरूपम् शरीरविशिष्टचैतन्यस्वरूपं यदस्ति तस्य निवारणं क्रियते शुद्धचैतन्यस्वरूपं तत्र व्यावर्त्यते तेन तदेव तद् खण्डने तु स्पष्टी भविष्यति एवम् अर्थवर्णने एव उपरि गच्छति तत्र जाया पुत्र वित्त पश्वादिनिष्ठ प्रियत्वयोगात् प्रियत्वं तु उक्तं किल प्रियत्वयोगात् नाम प्रियत्वनिरूपितत्वं जीवात्मन्येव भवति प्रियत्वनिरूपकत्वं जीवात्मन्येव भवति इति कृत्वा प्रियत्वयोगात् जीवात्मैव प्रतीयते आदौ मध्येपि विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति न प्रेत्य संज्ञास्ति इति उच्यते विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इत्यस्ति विज्ञानघनः नाम जीवः एतेभ्यः भूतेभ्यः समुत्थाय एतानि भूतानि त्यक्त्वा तान्येव अनुविनश्यति एतानि भूतान्येव अनुविनश्यति भूतानि अनु विज्ञानघनः नश्यति न प्रेत्य संज्ञास्ति पूर्वक्षरीत्यार्थः भूतानि अनु नश्यति नाम शरीरं नश्यति चेत् आत्मा नष्टः इति उच्यते देवदत्तो नष्टः इति उच्यते किं शरीरं नष्टं चेत् देवदत्तः नष्टः इति उच्यते न प्रेत्य संज्ञास्ति इति उक्तमस्ति न प्रेत्य मरणानन्तरं देवदत्तः यज्ञदत्तः इति संज्ञा अस्ति वा पूर्वक्षरीत्यार्थः सिद्धान्ते तु अन्यार्थः उत्पत्तिविनाशयोगात् स एवेति अवगम्यते तथा अन्ते च विज्ञातारम् अनेकेन विजानीयादिति विज्ञातारं क्षेत्रज्ञं कः विजानीयात् स एव ज्ञाता क्षेत्रज्ञ एव प्रतीयते न ईश्वरः अतः तन्त्रसिद्ध पुरुषप्रतिपादनपरम् इदं वाक्यमिति निश्चीयते अत्यन्तं संक्षेपेण भाष्यकारेण प्रकरणार्थः उक्तः तत्र मध्ये शङ्का क्रियते अमृतत्वस्य तु नाशः अस्ति वित्तेन इति उपक्रमः वर्तते तत्र याज्ञवल्क्यः स्वपत्नीं प्रति उक्तवान् पत्नी किं पृष्टवती कथं तेन अमृता स्यामिति स्याम् नु अहं तेन अमृता आहो नेति नेति होवाच याज्ञवल्क्यः यथैव उपकरणवता जीवितं तथैव ते जीवितं स्यात् अमृतत्वस्य तु नाशास्ति वित्तेन इति उपक्रमे दृश्यते एवञ्च अमृतत्वप्राप्ति उपायतया अमृतत्वप्राप्ति उपायः अत्र उपदिष्टः इदं वाक्यम् अमृतत्वप्राप्ति उपाय उपदेशपरं वाक्यम् अमृतत्वप्राप्ति उपाय उपदेशपरम् इदं वाक्यमिति अवगम्यते तत् कथं पुरुषप्रतिपादनपरत्वम् अस्य वाक्यस्य अमृतत्वप्राप्ति उपाय उपदेशपरम् इदं वाक्यम् पुरुषप्रतिपादनपरम् इदं वाक्यमिति कथम् उच्यते पुरुषस्य उपदेशः क्रियते चेत् अमृतत्वप्राप्ति उपाय उपदेशः भवितुमर्हति वा अमृतत्वप्राप्ति उपायस्तावत् ब्रह्मोपासनम् अमृतत्वप्राप्ति उपायः ब्रह्मोपासनम् तस्य उपदेशः अत्र क्रियते इति भाति परन्तु पुरुषप्रतिपादनपरत्वम् अस्य वाक्यस्य कथम् चेत् तदुच्यते अत एव ह्यत्र पुरुषप्रतिपादनं तदर्थमेव क्रियते कथम् तत्र तन्त्रैः तन्त्रं नाम साङ्ख्यतन्त्रं तन्त्रैः अचिद्धर्माध्यासवियुक्तपुरुषस्वरूप याथात्म्यविज्ञानमेव अमृतत्वहेतुत्वेन उच्यते अचिद्धर्माध्यासवियुक्त तेन किम् अचिद्धर्माः कर्तृत्व प्रभृतयः
कर्तृत्वादयः कर्तृत्व ज्ञातृत्व इच्छादयः कस्य धर्माः अचित् धर्माः बुद्धिधर्माः महत्तत्वस्य धर्माः तेषां तावत् पुरुषे अध्यासः क्रियते तादृश अध्यासवियुक्त पुरुषस्वरूपं यदि ज्ञायते तदेव पुरुषयाथात्म्यविज्ञानम् सर्वथा अयं पुरुषः कर्तृत्वेन इच्छावत्वेन ज्ञातृत्वेन धर्माधर्मवत्वेन ज्ञायते एवं तादृश अध्यासवत्वेन ज्ञायते नाम अध्यस्तकर्तृत्वादिमत्तया पुरुषज्ञानं तावत् अस्माकं वर्तते वयं पुरुषं कर्तृत्वादिमत्वेन जानीमः तद्वियुक्ततया यत् पुरुषस्वरूप याथात्म्यविज्ञानं वर्तते तद्वियुक्ततया पुरुषस्वरूपस्य यत् ज्ञानं तदेव पुरुषस्वरूप याथात्म्यविज्ञानं तदेव अमृतत्वहेतुत्वेन उच्यते अतः जीवात्मनः प्रकृतिवियुक्तं स्वरूपमेव अमृतत्वाय आत्मा वा अरे द्रष्टव्यः इत्यादिना उपदिश्यते आत्मशब्देन प्रकृतिवियुक्तं यत् शुद्धात्मस्वरूपं तदेव द्रष्टव्यत्वेन उच्यते अनन्तरं प्रश्नं करोति श्रोतव्यो मंतव्यो निधिध्यासितव्यः मैत्रेयी आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाते इदं सर्वं विदितम् इत्यस्ति किल एकविज्ञानेन सर्वविज्ञानम् उक्तमस्ति अस्य आत्मनः बहुत्वं तेषां मते सिद्धं पुरुषबहुत्वं सिद्धम् इति किल वर्तते पुरुषबहुत्वम् इति प्रयोगः वर्तते कारिकायां साङ्ख्यकारिकायां तत्र पुरुषस्य भोक्तृत्वम् उच्यते चेत् पुरुषबहुत्वमपि सिद्ध्यति तत्र वदति सत्यं पुरुषाणां बहुत्वं तेषां मते इष्टं तथापि प्रकृतिवियुक्तं स्वरूपं सदृशमेव वर्तते एकरूपमेव इति कृत्वा प्रकृतिवियुक्त स्वात्मयाथात्म्यविज्ञानेन सर्व एव आत्मानः विदिताः भवन्ति आत्मनि खलु अरे दृष्टे श्रुते मते इदं सर्वं विदितम् इत्यस्य आत्मानः सर्वेपि तेनैव आकारेण विदिताः इत्यर्थः तत्र विशिष्टं कारणं विशिष्टं कार्यम् इति सिद्धान्तः तेषां नास्ति किल तर्हि आत्मनि खलु अरे दृष्टे इदं सर्वं विदितम् इत्युक्तौ अचेतनाः अपि विदिताः इति व्याख्यानं तु तन्मतरीत्या न घटते इदं सर्वम् अनन्तरं ब्रह्म तं परादाद्योऽन्यत्रात्मनः सर्वब्रह्मवेद क्षत्रं तं परादात् लोकास्तं परादुः योऽन्यत्र आत्मः लोकान् वेद इदं ब्रह्म इदं क्षत्रम् इमा लोकाः इत्यस्ति इमे लोकाः इमे देवाः इमे वेदाः इमानि भूतानि इत्युक्त्वा इदं सर्वं यदयमात्मा इति आत्म ऐकात्म्योपदेशः वर्तते तत्कथं सङ्गच्छति इदं सर्वं यत् अयमात्मा सर्वं आत्मना एकीभावापन्नम् सर्वं चेतनाचेतन वस्तुजातम् आत्मना एकत्वमापन्नम् इत्युक्तम् देवादिस्थावरान्तेषु सर्वेषु भूतेषु आत्मस्वरूपस्य ज्ञानैकप्रकारत्वात् देवादिस्थावरान्तेषु सर्वेषु भूतेषु आत्मस्वरूपं ज्ञानैकप्रकारः भवति इति कृत्वा इदं सर्वं यदयमात्मा इति ऐकात्म्योपदेशः इदं सर्वं यदयमात्मा इति ऐकात्म्योपदेशः
ज्ञातं वा? देवाद्याकाराणाम् आत्माकारत्वात् पश्यतु, इदं सर्वम् एवम् आत्मा इत्यत्र सर्वेषु भूतेषु आत्मस्वरूपं ज्ञानैकप्रकारकं वर्तते। तर्हि किमायाति? इदं सर्वम् आत्मैव, इदं सर्वम् आत्मैव नाम ज्ञानैकप्रकारः आत्मैव इत्युच्यते। ज्ञातं वा? तत्र देवाद्याकारस्य अनात्माकारत्वात् तस्य तदनन्यत्वम् उक्तम्। तस्मात् आत्मनः अन्यत्वदर्शनं नाम निष्कृष्टस्वरूपव्यतिरिक्तदेवाद्याकारदर्शनमिति तस्य अनर्थहेतुत्वम् उच्यते इत्यर्थः इति श्रुतप्रकाशिका। तत्र सर्वं तं परादात् योऽन्यत्र आत्मनः सर्वं वेद इत्यस्ति किल? सर्वं तं परादात् नाम निन्दितवान् इत्यर्थः। प्रकृते तावत् निन्देयुः इत्यर्थः, निन्देत् इत्यर्थः। यः आत्मनः अन्यत्र सर्वं वेद इत्यस्ति, तस्य व्याख्यानं श्रुतप्रकाशिकायां क्रियते। देवाद्याकारः अनात्माकारः, तस्य तदनन्यत्वम् उक्तम्। देवाद्याकारः अनात्माकारः, तस्य तदनन्यत्वम् उक्तम् इति पङ्क्तिरस्ति। तदनन्यत्वं भाष्ये अन्यत्वनिषेधः इति अस्ति। देवाद्याकारस्य अनन्तरं पङ्क्तिः श्रुतप्रकाशिकायां तस्य देवाद्याकारस्य अनात्माकारत्वात् तस्य तदनन्यत्वम् उक्तम्। तस्मादात्मनः अन्यत्वदर्शनं नाम निष्कृष्टस्वरूपव्यतिरिक्तदेवाद्याकारदर्शनम् इति तस्य अनर्थहेतुत्वम् उच्यते इत्यर्थः। सम्यक्। देवाद्याकारः अनात्माकारः, तस्य तदनन्यत्वम् उक्तम्। तस्य देवाद्याकारस्य तदनन्यत्वम् उक्तम्, आत्मापेक्षया अनन्यत्वम् उक्तम् इति। देवाद्याकारः अनात्माकारः इति उच्यते, अनन्तरं तद् अनन्यत्वम् उच्यते कथम् इति चेत् तदेकत्वं तु उक्तं, तद् अनन्यत्वम् उक्तं। कोऽर्थः इति चेत् तस्मात् आत्मनः अन्यत्वदर्शनं नाम निष्कृष्टस्वरूपव्यतिरिक्तदेवाद्याकारदर्शनम्। निष्कृष्टस्वरूपव्यतिरिक्तदेवाद्याकारदर्शनमिति अयमाशयः। अत्र आत्मा तावत् ज्ञानैकाकारस्य आत्मनः देवाद्याकारेण यद् ज्ञानं भवति तद् अनर्थेयः। देवः, मनुष्यः, तिर्यक् इति यद् दर्शनं भवति तद् अनर्थहेतुः इत्यर्थः। इदानीं मूलपङ्क्तिः दृश्यताम्। देवादिस्थावरान्तेषु सर्वेषु भूतेषु आत्मस्वरूपस्य ज्ञानैकप्रकारत्वात् इदं सर्वं यद् अयमात्मा इत्युक्तम्। तत्र सर्वम् इदं सर्वं देवादिवस्तु सर्वं, देवमनुष्यादिवस्तु सर्वं सर्वम् आत्मैव। देवादिस्थावरान्तेषु सर्वेषु भूतेषु आत्मस्वरूपस्य ज्ञानैकप्रकारत्वात्
इदं सर्वं यदयमात्मा इति ऐकात्म्य उपदेशः आत्मस्वरूपं ज्ञानैकप्रकारकं वर्तते। अतः इदं सर्वं यत् अयमात्मा नाम आत्मस्वरूपम् ऐकात्म्योपदेशः नाम सर्वत्र ज्ञानैकाकारं वस्तु अस्ति इत्यर्थः। ज्ञानैकाकारं वस्तु सर्वत्र वर्तते इति। देवाद्याकाराणाम् अनात्माकारत्वात् पंक्ति देवाद्याकाराणाम् अनात्माकारत्वात् सर्वं तं परादाद् इत्यादिना अन्यत्र निषेधश्च। अनात्माकारः देवाद्याकारः। अतः आत्मनां देवादिरूपेण दर्शनं यदि भवति तदानीम् अनर्थः भवति इति। पूर्ववाक्यस्य अर्थः ज्ञातो वा? प्रकारैक्यात् ऐक्यम् उक्तं पूर्वस्मिन् वाक्ये। ज्ञानैकप्रकारत्वात् आत्मनां सर्वेषां प्रकारैक्यनिबन्धनः इदं सर्वं यद् अयमात्मा इति। प्रकारैक्ये च तत्त्वव्यवहारः मुख्य एव इति भाष्यं जिज्ञासाधिकरणे। यथा अयं गौ सेयं गौः इति प्रकारैक्ये तत्त्वव्यवहारः मुख्य एव इत्यस्य मुख्यप्रायः इति अर्थवर्णनं कृतं। मम साधर्म्यमागताः इत्यादौ तद्वत् अत्रापि गौणः व्यवहारः इदं सर्वं यद् अयमात्मा इति। पूर्वपक्षरीत्या आकारस्य ज्ञानस्य एकत्वात् ज्ञानैकप्रकारः अयमात्मा इति कृत्वा ज्ञानैकप्रकारः आत्मा सर्वत्र वर्तते इति कृत्वा इदं सर्वं यत् अयमात्मा इति तावानेव अर्थः। यत्र हि द्वैतमेव भवति इति च नानात्वनिषेधेन एकस्वरूपे हि आत्मनि देवादिप्रकृतिपरिणामभेदेन नानात्वं विच्छेत्युच्यते। यत्र हि द्वैतमेव भवति तदितरं पश्यति इत्यस्ति। सहोवाच न वा अरे मोहं ब्रवीमि अविनाशी वा अरे अयमात्मा अनुच्छित्ति धर्म। यत्र हि द्वैतमिव भवति तत् इतरं पश्यति तदितरं जिघ्रति तदितरं रसयते तदितरं अभिवदति तदितरं शृणोति इति प्रयोगः वर्तते। तत्र यत्र हि द्वैतमिव भवति यत्र हि यदा द्वैतम् इव भवति अनुभवति इत्यर्थः। तदा नानात्वनिषेधेन एकस्वरूपे हि आत्मनि देवादिप्रकृतिपरिणामभेदेन देवः मनुष्यः तद्यत् स्थावरः इति ज्ञानं यदा भवति तद् नानात्वं मिथ्या तच्च नानात्वं मिथ्या इति उच्यते। तस्य हवा एतस्य महतो भूतस्य निश्वसितम् एतद् यद् ऋग्वेदः इत्याद्यपि प्रकृतेः अधिष्ठातृत्वेन पुरुषनिमित्तत्वात् जगदुत्पत्तेः उपपद्यते। इदं वाक्यं चतुर्थे प्रपाठके वर्तते। तस्य हवा एतस्य महतो भूतस्य निश्वसितमेतद् ऋग्वेदः इति ऋग्वेदादीनां कारणत्वं पुरुषे कथं सम्भवति सांख्यपुरुषे इति चेत् तदपि प्रकृतेः अधिष्ठातृत्वेन पुरुषनिमित्तत्वात् जगदुत्पत्तेः उपपद्यते। प्रकृतेः अधिष्ठातृत्वेन पुरुषः निमित्तं भवति। पुरुषनिमित्तत्वेन जगदुत्पत्तेः प्रकृतेः अधिष्ठातृत्वेन पुरुषस्य निमित्तत्वात् जगदुत्पत्तेः उपपद्यते। प्रकृतेः अधिष्ठातृत्वेन पुरुषः निमित्तं भवति। पुरुषस्य निमित्तत्वात् हेतोः जगदुत्पद्यते इति कृत्वा
कृत्वा पुरुषनिमित्तकत्वात् उत्पत्तेः पुरुषनिमित्तकत्वात् तथा वक्तुं शक्यते पुरुषनिमित्तकत्वात् जगदुत्पत्तिः इति अन्वयः युज्यते परन्तु प्रकृतेः अधिष्ठातृत्वेन कथमन्वयति अधिष्ठातृत्वेन निमित्तत्वं तादृशनिमित्तकं कथम् अन्वयः कथम् प्रकृतेः अधिष्ठातृत्वेन पुरुषस्य निमित्तत्वं भवति अधिष्ठातृत्वेन इत्यस्य तृतीयाया अभेदः अर्थः प्रकृतिनिरूपितं यद् अधिष्ठातृत्वं तदभिन्नं यद् पुरुषनिष्ठं निमित्तत्वं तस्माद्धेतोः जगदुत्पद्यते इत्यर्थः बहुरीः नापेक्षितः इति भाति एवम् अस्मिन् वाक्ये पुरुषपरे निश्चिते सति इदं वाक्यं पुरुषपरमिति निश्चिते तदैकार्थ्यात् सर्वे वेदान्ताः तन्त्रसिद्धं पुरुषमेव अभिदधति इति अस्मिन् वाक्ये बृहदारण्यके षष्ठपाठके यानि वाक्यानि सन्ति इदं महावाक्यम् आदिमध्य अवसान परामर्शयुक्तम् इदं वाक्यं यदि पुरुषपरमिति निश्चीयते तर्हि सर्वे वेदान्ताः तन्त्रसिद्धं पुरुषमेव अभिदधति इति कृत्वा तदधिष्ठिता प्रकृतिरेव जगदुपादानं नेश्वरः इति पूर्वपक्षः अत्र व्याख्याने उक्तमस्ति जीवाधिष्ठितप्रधानात् आकाशगुणशब्दोत्पत्तिः इति वेदः शब्दः किल आकाशगुणः शब्दः जीवाधिष्ठितप्रधानात् उत्पद्यते इति यदि श्रुतप्रकाशिकायाम् उक्तम् अत्र सर्वे वेदान्ताः तन्त्रसिद्धं पुरुषमेव अभिदधति इत्युक्तं किल तथा सति अयोगव्यवच्छेदप्रतिक्षेपः लब्धः एतावत्पर्यन्तं किम् उक्तम् आनुमानिकाधिकरणे अन्यत्र च कानिचित् वाक्यानि तत्र प्रधानस्य जगत्कारणत्वं वदन्ति कानिचित् वाक्यानि तत्र प्रधान अधिष्ठातुः पुरुषस्य जगत्कारणत्वं वदन्ति तस्यापि जगत्कारणत्वं भवतु ब्रह्मण एव तस्यापि जगत्कारणत्वं भवतु इति रीत्या उक्तम् मध्ये कारणत्वेन च आकाशादिषु इत्यधिकरणे अयोगव्यवच्छेदः अत्र क्रियते इति प्रश्ने अनियोगव्यवच्छेदः सर्वत्र वक्तव्यः इति निर्बन्धो नास्ति इति व्याख्यानं कृतं स्मर्यते वा इदानीं पूर्वपक्षी किं करोति सर्वे वेदान्ताः इति कथनेन ब्रह्म कारणं भवति ब्रह्मभिन्नमपि कारणं भवतु इति प्रश्नातेन स्थापितः ब्रह्मणः जगत्कारणत्वं नास्त्येव इति उक्तम् तर्हि जगत्कारणत्व अयोगः इदानीं शङ्कितः पूर्वपक्षिणा तर्हि पादसङ्गतिः कथं भवति इत्यादिकं चेत् पूर्ववत् इत्युक्तम् पूर्ववत् चेत् तत्र योगव्यवच्छेदः अत्र क्रियते चेत् कारणत्वाधिकरणे एव अत्रापि दोषः नास्ति इति वक्तव्यम् एवं प्राप्ते प्रत्यक्षमहे वाक्यान्वयादिति सर्वेश्वर एव अस्मिन् वाक्ये प्रतीयते अस्मिन् वाक्ये सर्वेश्वर एव प्रतीयते कुतः एवमेव हि वाक्यावयवानाम् अन्योन्यावयव समञ्जसो भवति वाक्यान्वयात् वाक्यशब्दस्य वाक्यावयवाः अर्थः अन्वयशब्दस्य अन्योन्यान्वयार्थः वाक्यावयवानाम् अन्योन्य अन्वयः एवमेव हि समञ्जसो भवति तर्हि किं भवति वाक्यान्वयात् अन्यथा वाक्यान्वयो न स्यात् तर्कः अनुमानं वक्तव्यमिति निर्बन्धो नास्ति अन्यथा वाक्यावयवानाम् अन्योन्यम् अन्वयः न स्यात् यदि इदं प्रकरणं सर्वेशपरं न स्यात् तर्हि वाक्यावयवानाम् अन्योन्यम् अन्वयः
युक्तो न भवति। तदेव सम्यक् प्रतिपादयति अमृतत्वस्य तु नाशास्ति वित्तेन इति याज्ञवल्क्येन अभिहिते येनाहं नामृता स्याम् किमहं तेन कुर्याम् यदेव भगवान् वेद तदेव मे ब्रूहि। अत्र भगवान् इत्येव पाठः वर्तते। मया भगवान् इति न यदेव भगवान् वेद भगवान् यदेव वेद तदेव मे ब्रूहि इति अमृतत्व अनुपायतया वित्तादीनाम् अनादरः कृतः। सा मैत्रेयी अमृतत्वप्राप्त्युपायमेव प्रार्थितवती। तस्यै अमृतत्वप्राप्त्युपायं प्रार्थितमत्यै द्रष्टव्यत्वेन किम् उक्तम्? ब्रह्मैव उक्तं भवति। जीवात्मस्वरूपं वक्तुं न शक्यते। कुतः? श्रुत्यन्तरं पश्यतु। तमेवं विदित्वा अतिमृत्युमेति, तमेवं विदित्वा मृत्युमत्येति। तमेव इति पाठः, तमेवम् इति अस्ति तत्र। तमेव विदित्वा अतिमृत्युमेति, तं विदित्वैव मृत्युम् अत्येति। तमेवं विद्वान् अमृतः भवति नान्यः पन्थाः। अत्र न तमेवम् इति पाठः युक्तः। अमृतत्वस्य परमपुरुषवेदनैक उपायकत्वं प्रतिपाद्यते। परमपुरुषवेदनेनैव अमृतत्वं भवति इति श्रुत्यन्तरे प्रतिपादितं वर्तते। अमृतत्व उपायं पृष्टवती सा। तर्हि अमृतत्व उपायः अन्यत्र परमपुरुषवेदनम् इति स्पष्टम् उक्तमस्ति। तर्हि अत्रापि अमृतत्वोपायः याज्ञवल्क्येन प्रार्थनानन्तरम् उपदिष्टः ब्रह्मोपासनमेव भवितुमर्हति। सः उक्तवान् पूर्वपक्षी जीवात्मस्वरूपज्ञानमपि परमपुरुषः प्राप्त्युपायः किल। जीवात्मस्वरूपज्ञानमपि परमपुरुषप्राप्त्युपायः किल इति तत्र उच्यते परमपुरुषस्य विभूतिभूतः प्राप्ता आत्मा। अर्थपञ्चके वर्तते किल। अर्थपञ्चके प्राप्तिपायं फलं चैव तथा प्राप्तिविरोधी च वदन्ति सकला वेदा सेतिहास पुराणक। तत्र प्राप्तुश्च प्रत्यगात्मनः इत्यस्ति किल। प्राप्ता प्रत्यगात्मा अर्थपञ्चके अन्तर्गतः। तस्य ज्ञानम् अस्माकम् अत्यावश्यकम्। परन्तु अपवर्ग उपाय साधनं परमपुरुषवेदनं तत् साधनतया वेदितव्यं। स्वतः एव मोक्षोपायत्वेन शुद्धात्मस्वरूपज्ञानं नोक्तम्। शुद्धात्मस्वरूपज्ञानं स्वतः एव मोक्षोपायत्वेन नोक्तम्। अतः अत्र परमात्मैव अमृतत्वोपायतया द्रष्टव्य इत्यादिना उपदिश्यते। एवं चतुर्थे तस्य हवाय तस्य महतो भूतस्य निश्वसितम् एतद् यदृग्वेद इत्यादिना कृत्स्नस्य जगतः कारणत्वम् उच्यते। कृत्स्नस्य जगतः कारणत्वम् इत्यत्र षष्ठ्यर्थः निरूपितत्वम्। कृत्स्नाभिन्न जगन्निरूपितं यत् कारणत्वं तत् परमपुरुषादन्यस्य कर्मपरवशस्य मुक्तस्य निर्व्यापारस्य च पुरुषमात्रस्य न सम्भवति। पश्यतु, कर्मपरवशः संसारी तस्य न भवति। मुक्तस्य भवति वा चेत् मुक्तः निर्व्यापारः। निर्व्यापारो नाम जगद्व्यापाररहितः इत्यर्थः। मुक्तः निर्व्यापारः नाम अद्वैतमतसिद्धनिर्विशेषब्रह्मण मुक्तस्य जगद्व्यापाररहितस्य कारणत्वं न भवति किल। पुरुषमात्रस्य न सम्भवति। अत्र व्याख्याता टीकाकारः लिखति बद्धस्य सर्वज्ञत्वादि अयोगात् मुक्तस्य जगद्व्यापारशून्यत्वाच्च कृत्स्नजगत्कारणत्वं न सम्भवति इत्यर्थः। पुरुषमात्रस्य जीवमात्रस्य अल्पशक्तित्वं मात्र च अभिप्रेतम् इत्यस्ति। पुरुषमात्रस्य न सम्भवति इति। यद्वा इति तदेव अत्र अहं वक्तुकामः।
कर्मपरवशस्य मुक्तस्येति पदाभ्यां स्वपक्षे सर्वावस्थस्य जीवस्य जगत्कारणत्व अनुपत्तिरुक्ता। स्पष्टम्। सांख्यमते तावत् तदनुपत्तिः उच्यते। कर्मपरवशस्य मुक्तस्य इति पदद्वयेन स्वपक्षे जीवस्य जगत्कारणत्व अनुपत्तिः उक्ता। सांख्यमते तावत् तदनुपत्तिः उच्यते। स्वपक्षेऽपि अनुपत्तिः जीवस्य जगत्कारणत्वं नास्तीति, सांख्यमतेऽपि अनुपत्तिः निर्व्यापारस्य पुरुषमात्रस्य इति। तत्र निर्व्यापारशब्दस्य प्रथमव्याख्याने जगद्व्यापाररहितस्य इत्यर्थः, द्वितीयव्याख्याने निर्व्यापारशब्दस्य पुष्करपदाशवं निर्लेपस्य इत्यर्थः। तथा आत्मनो वा अरे दर्शनेन इत्यादिना एकविज्ञानेन सर्वविज्ञान अभिधीयमानं सर्वात्मभूते परमात्मन्येव अवकल्पते। भवतां मते एकविज्ञानेन सर्वविज्ञानं वक्तुं न शक्यते। भवता एवं वक्तव्यं सर्वे आत्मानः ज्ञाताः इति, परन्तु सर्वशब्दस्य असङ्कोचवृत्तेः असङ्कोचेन सर्वशब्दस्य वृत्तेः स्वीकारात् तर्हि चेतनाचेतनोभयं स्वीकर्तव्यम्। सर्वे आत्मानः ज्ञाताः इति कथनम् अयुक्तम्। तत्रापि सर्वे आत्मानः ज्ञाताः इत्यत्र गौणत्वेन वक्तव्यम्। यथा सेयं गौः इत्यत्र उक्तं किल, सैवेयं गौः गौः इत्यत्र भाष्ये पङ्क्तिः उक्ता। तत्र मुख्यव्यवहारः इत्यत्र मुख्यप्रायः इति व्याख्यानं कृतमस्ति। यदि साधर्म्यम् आश्रित्य ऐक्यव्यवहारः क्रियते, सः व्यवहारः गौणव्यवहारः, मुख्यप्रायः। अस्माकं सिद्धान्ते ब्रह्मैव जगत्कारणं, ब्रह्मैव जगत्कार्यं, ब्रह्मैव कारणं, ब्रह्मैव कार्यम् इति स्वीकारात् अस्माकं पक्षे गौणत्वं नास्ति। प्रकारैक्ये च तत्त्वव्यवहारः मुख्य एव इत्युक्तं किल, तत्र मुख्यप्रायः इति वर्णनं व्याख्यानैः कृतम्। अतः भवतां मते गौणत्वमपि वर्तते। तदेव पुनः शङ्कते सः, एकरूपत्वात् आत्मनाम् एकात्मविज्ञानेन सर्वात्मविज्ञानम् उच्यते इति। तदयुक्तम् अचेतनप्रपञ्चज्ञानाभावेन सर्वविज्ञानाभावादिति। प्रतिज्ञायाः उत्पादनेन इदं ब्रह्म, इदं क्षत्रम् इति आरभ्य इदं सर्वम् इदयमात्मा इत्यादि प्रत्यक्षसिद्धं चिदजन्मिश्रं प्रपञ्चम् इदमिति निर्दिश्य एतदयमात्मा इति ऐकात्म्योपदेशश्च परमात्मने उपपद्यते। तत्र प्रत्यक्षसिद्धं वस्तु श्रुत्या प्रदर्श्यते, इदम् इदमिति। प्रत्यक्षसिद्धं तावत् चिदजन्मिश्रं वस्तु। चिदजन्मिश्रं वस्तु प्रत्यक्षसिद्धं प्रदर्श्य ब्रह्म तादात्म्यम् उच्यते, आत्मतादात्म्यम् उच्यते। तच्च आत्मतादात्म्यम् आत्मशब्देन जीवात्मनः स्वीकारे न सम्भवति। आत्मशब्देन जीवात्मनः स्वीकारे अचेतनांशे तत्तादात्म्यम् अनुपन्नम् इत्यभिप्रायः। तदेव वदति, न हि इदं शब्दवाच्यं चेतन्मिश्रं जगत् पुरुषेण अचित्संसृष्टेन संसारिणा तद्वियुक्तेन स्वरूपेण वा अवस्थितेन च ऐक्यमुपगच्छति। ऐक्यं तु नोपगच्छति। अत एव सर्वं तं परादाद् योऽन्यत्र आत्मा सर्वं वेद इति व्यतिरिक्तत्वेन सर्ववेदन निन्दा च। तथा च प्रथमे मैत्री ब्राह्मणे महद्भूतमनन्तमपारमिति श्रुता महत्वादय गुणः परमात्मनेव सम्भवन्ति। अतः स एवात्र प्रतिपाद्यते। एवं निन्दावचनमपि सङ्गच्छते परमात्मपरत्वे, यतः ऐक्यं तु भवति। विशिष्टं ब्रह्म कारणं, विशिष्टं ब्रह्म कार्यमिति पक्षे क्लेशः नास्ति।
अचित्संसृष्टेन संसारिणा वा तद्वीक्तेन स्वरूपेण वा चेतन्मिश्रस्य जगतः ऐक्यं कथं वक्तुं शक्यते? ऐक्यं वक्तुं न शक्यते इति। प्रथमे मैत्रेयी ब्राह्मणे नाम चतुर्थप्रपाठके महद्भूतम् अनन्तमपारम् इति तत्र महत्वादयः गुणाः उक्ताः, तेऽपि ब्रह्मपरत्वे एव सङ्गच्छन्ते। अत्र व्याख्याने श्रुतप्रकाशिकायां प्रथमे चेति मैत्रेयी ब्राह्मणानाम् अनेकत्वात् प्रथम इति विशेषितम् इत्यस्ति। तत्र मैत्रेयी ब्राह्मणानाम् इति बहुवचनम् अविवक्षितम् इति लिखति तत्र भावप्रकाशिका। यतः द्वयमेव वर्तते, मैत्रेयी ब्राह्मण अत्र अस्ति षष्ठे, चतुर्थे च वर्तते। मैत्रेयी ब्राह्मणानाम् इति बहुत्वं बहुवचनप्रयुक्तम् अविवक्षितम् इति वदति। प्रधानप्रश्नः, पति जाया पुत्र वित्त पश्वादि प्रियान्वयः जीवात्मनः एव भवति, परमात्मनः तु नास्ति किल। तत्र पति जाया पुत्र वित्त पश्वादि प्रियान्वयिनः जीवात्मनः उपक्रमे तु अन्वेष्टव्यतया प्रतिपादनात् तद्विषयमेवेदं वाक्यम् इति। तद्विषयमेवेदं वाक्यम् तदन्वयिनः प्रियान्वयिनः पत्यादिप्रिय अन्वयिनः पत्यादिप्रिय सम्बन्धिनः जीवात्मनः अन्वेष्टव्यत्वम् उच्यते। कुत्र उक्तम् इति चेत् आत्मनस्तु कामा इत्यारभ्य आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यः इत्युक्तम्। तद् अन्वेष्टव्यत्वं तत्रैव उक्तम्। उपक्रमे तु अन्वेष्टव्यतया तद्विषयमेव इदं वाक्यम् इति तदैक्तम्। आत्मनस्तु कामाय इति आत्मशब्देन जीवात्मा इति उच्यते, तर्हि आत्मावारे द्रष्टव्य इत्यनेन अन्वयः स्यात्। पश्यतु, आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यः इत्यत्र आत्मनः द्रष्टव्यत्वम् उक्तम्। द्रष्टव्यत्वं तत्र मया पूर्वमेव उक्तम्। द्रष्टव्यः निधिध्यास्तव्यः इति पदाभ्याम् उपासितव्यत्वम् उच्यते। उपासनं विधीयते, पदद्वयेन उपासनं विधीयते इति अस्माकं परमसिद्धान्तः। आत्मावारे द्रष्टव्यः इति आत्मनः द्रष्टव्यत्व उपयोगितया तत्र द्रष्टव्यत्वम् उक्तम् इति। आत्मनः द्रष्टव्यत्व इत्युक्त आत्मनो द्रष्टव्यत्वम् यदस्ति सदुपायतया आत्मनस्तु कामाय इति उपदिष्टमिति प्रतीयते। यदा एकवाक्यत्वमस्ति, आत्मनस्तु कामाय आत्मनः कामसम्पत्तये काम्यन्ते इति कामाः आत्मनः इष्टसम्पत्तये इति यावत् इष्टशब्देन सुखम् उच्यते। आत्मनः सुखादिसम्पत्तये इति श्रुतप्रकाशिका। न च जीवात्मनः इष्टसम्पत्तये पत्यादयः प्रियाः इत्युक्ते को दोषः? तत्र वदति जीवात्मनः इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति इत्युक्ते तस्य जीवस्य स्वरूपम् अन्वेष्टव्यं भवति। पश्यतु, जीवात्मनः इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति इत्युक्तौ तस्य जीवस्य स्वरूपम् अन्वेष्टव्यम् इति न च भवति। जीवात्मा शुद्धस्वरूपः, तस्य इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति इति कथनम् अयुक्तम्। यतः प्रियमेव हि अन्वेष्टव्यम्। पश्यन्तु, जीवात्मनः इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति इत्युक्ते सति तस्य जीवस्य स्वरूपम् अन्वेष्टव्यमिति कथम् अयुक्तम्। जीवात्मनः इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति, तर्हि ये प्रियाः भवन्ति ते किल अन्वेष्टव्याः। प्रियवियुक्तं शेषिणः स्वरूपं न, नाम शरीरविशिष्टं यद्रूपं वर्तते, शरीरविशिष्टं यद्रूपं वर्तते तदेव सर्वदा अन्वेष्टव्यं भवति।
शरीरविशिष्टं यद् रूपं वर्तते तदेव अन्वेष्टव्यं भवति। यत् शरीरविशिष्टं रूपं किल प्रियं वर्तते, शरीरविशिष्टं रूपं प्रियं भवति, शरीररहितं शुद्धस्वरूपम् अन्वेष्टव्यम् इति कथं वक्तुं शक्यते? यस्मात् आत्मनः इष्टसम्पत्तये पत्यादयः प्रिया भवन्ति तस्मात् पत्यादिप्रियं परित्यज्य तद्वियुक्तम् आत्मस्वरूपम् अन्वेष्टव्यमिति असङ्गतं भवति। ज्ञातं वा? कथम् अनन्वितत्वम्? यस्मात् आत्मनः इष्टसम्पत्तये पत्यादयः प्रियाः भवन्ति तस्मात् पत्यादिप्रियं परित्यज्य तद्वियुक्तम् आत्मस्वरूपम् अन्वेष्टव्यमिति असङ्गतं भवति। परित्यागः उक्तो वा? परित्यागः प्रियस्य परित्यागः अर्थात् लभ्यते। नहीं, प्रियस्वरूपं प्रियं परित्यज्य तत्र श्रुतौ प्रियं परित्यज्य इति तु नास्ति इति किल, सत्यम् अर्थात् लभ्यते। भवता तथा किल व्याख्यानं क्रियते, तथा किल व्याख्यानं क्रियते, अन्यथा भवताम् अनुपत्तिः। भवतां किं भवति, पत्यादि प्रियम् अपरित्यज्य जीवात्मस्वरूपम् अन्वेष्टव्यम् इत्युक्तौ अत्र पतिः अन्वेष्टव्यः, जाया अन्वेष्टव्या, पुत्रः अन्वेष्टव्यः, पशुः, वित्तं पशुः सर्वम् अन्वेष्टव्यम् इति स्यात्। तर्हि तन्त्रसिद्धान्तः न भविष्यति। तन्त्रसिद्धान्तरीत्या शुद्धात्मस्वरूपम् अध्यासरहितम् अन्वेष्टव्यम् इति किल वक्तव्यम्। तद् उच्यते चेत् अयं विरोधः भवति। तत्र भवतां पक्षे अनभिमतार्थः अपि भविष्यति। कथं? प्रत्युत न पत्यादिशेषतया पत्यादीनां प्रियत्वम् अपि तु आत्मशेषतया पत्यादीनां प्रियत्वम् इत्युक्ते स्वशेषतया ते ये उपादेयाः स्युः। पश्यतु, पत्यादिशेषतया पत्यादीनां प्रियत्वं नास्ति। पत्यादिशेषतया पत्यादीनाम् इत्यस्ति, जायादीनाम् इति स्यात्। तदेव उच्यते। भवतां मते पत्यादिशेषतया पत्यादीनां प्रियत्वम् अपि तु आत्मनशेषतया पत्यादीनां प्रियत्वम् इत्युक्ते स्वशेषतया ते ये उपादेयाः स्युः। अयम् आशयः तत्र पूर्वं भवता आत्मनः शुद्धस्वरूपम् अन्वेष्टव्यम् इत्युक्तं तदानीम् अनुपत्तिरुक्ता। एवम् उच्यताम्, एवं वक्तव्यम् आपतति। पत्यादिशेषतया पत्यादीनां प्रियत्वं नास्ति। पत्यादिशेषतया इत्यस्य पत्युः इष्टसम्पत्त्यर्थं पत्यादयः न प्रियाः। पत्युः इष्टसम्पत्त्यर्थं पतिः न प्रियः, अपि तु आत्मनशेषतया आत्मनः इष्टसम्पत्त्यर्थं पतिप्रियः इत्युक्तौ स्वशेषतया ते उपादेयाः स्युः। स्वशेषतया ते उपादेयाः स्युः इत्युक्तौ तत्र किं भवति, आत्मनः शेषतया पत्यादयः प्रियाः भवन्ति। प्रत्युत न पत्यादिशेषतया पत्यादीनां प्रियत्वम्।
प्रत्युत न पत्यादिशेषतया पत्यादीनां प्रियत्वम् अपि तु आत्मनशेषतया पत्यादीनां प्रियत्वमित्युक्ते स्वशेषतया ते एव उपादेयाः स्युः इति पङ्क्तिः। अस्य अर्थः प्रत्युत इति ग्रन्थेन किम् उच्यते इति चेत् आत्मस्वरूपं शुद्धम् अन्वेष्टव्यमिति उच्यते चेत् असङ्गतिः भवति। प्रत्युत इत्यनेन अनभिमतार्थ आपत्तिः भवतां मते उच्यते। कथम् इति चेत् नवाने पत्युः कामाय पतिः प्रियो भवति इत्यत्र एवम् अर्थवर्णनं क्रियताम्। पतिशेषतया पतिः प्रियः न भवति। पतिनिष्ठ अतिशयम् आधातुं पतिः प्रियः न भवति। नाम पत्युः उपकारार्थं पतिः प्रिया न भवति। किन्तु आत्मनः कामाय इत्युक्तौ आत्मनः इष्टनिर्वृत्तये पतिप्रियो भवति। आत्मशब्देन जायादिकं स्वीक्रियताम्। जायायाः तत्र इष्टनिर्वृत्तये पतिप्रियो भवति। तर्हि किं कर्तव्यम्? तर्हि शेषित्वं कस्य आगतम्? जायादीनाम् आगतम्। शेषित्वं कस्य आगतम्? जायादेः आगतम्। प्रतिसम्बन्धि पदार्थस्य शेषित्वम् आगतम्। तर्हि शेषित्वं यस्य आगतम् तदेव वस्तु अन्वेष्टव्यं स्यात्। का अनुपत्तिः तथा सति इति चेत् सर्वार्थपरित्यागेन द्रष्टव्यत्वम् उक्तमस्ति। इदानीं पति, जाया, पुत्र, वित्त, पश्वादेः सर्वस्यापि अन्वेष्टव्यत्वं भवति चेत् इदं तावत् अमृतत्व उपायः न भवति किल। सर्वार्थत्यागेन किल ब्रह्मोपासन सर्वार्थत्यागपूर्वकं सा मैत्रेयी अमृतत्व उपायं पृष्टवती। तस्याः सविधे एते एव पदार्थाः अन्वेष्टव्याः इत्युक्ते अनर्थः भवति इति अभिप्रायः। परन्तु पूर्वपक्षे आत्मनस्तु कामाय इत्यत्र आत्मशब्दस्य शुद्धात्मस्वरूपे अर्थः। शुद्धात्मस्वरूपम् अर्थः इत्युक्तौ दोषः पूर्वमुक्तः। भवतां मते एवमपि आपाद्यते इति प्रत्युत इति ग्रन्थेन उच्यते। तर्हि स्वशेषितया ते उपादेयाः स्युः इत्येव स्यात् किल। जाया एव शेषी चेत् स्वशेषतया प्रियत्वमित्युक्ते स्वशेषतया तये उपादेयाः स्युः। स्वशेषतया इत्यस्य शेषी द्रष्टव्यो वा? पत्युः जाया शेषी इति कृत्वा सा एव द्रष्टव्या। आत्मनशेषतया पत्यादीनां प्रियत्वमित्युक्ते स्वशेषतया इति किल पङ्क्तिरस्ति। स्वपदेन प्रतिसम्बन्धी शेषतया
प्रतिसम्बन्धिशेषत्वं कुत्र अस्ति? पत्यादि स्वं तत्र जाया प्रतिसम्बन्धि। तर्हि जायादे मया तु कथम् अर्थवर्णनं कृतं? जायादीनां शेषीभूतानाम् अन्वेष्टव्यत्वापत्तिः इति मया उक्तम्। परन्तु स्वशेषतया इति किल पवित्रमस्ति। तर्हि पत्यादीनाम् अन्वेष्टव्यत्वं महोदयम् अभवत् पत्यादीनां प्रियत्वम् इत्युक्ते स्वशेषतया तयेव उपादेयाः स्युः इत्युक्तौ ये शेषभूताः भवन्ति ये शेषभूताः भवन्ति तैरेव मम अतिशयाः भवन्ति इति कृत्वा ते शेषभूताः भवन्ति। न तथा नास्ति। एकं शेषभूताः भवन्ति। आत्मनः शेषतया पत्यादीनां प्रियत्वम् इत्युक्ते स्वशेषतया पत्यादीनां स्वशेषतया इति मया कृतः। पत्यादीनां स्वशेषतया ते एव ये शेषिणः ते एव उपादेयाः स्युः। स्वशेषतया इत्यस्य मया अर्थः एवं स्वीकृतः। पत्यादयः यतः शेषाः जाताः अतः ये शेषिणः ते उपादेयाः स्युः। परन्तु तथा वक्तुं न शक्यते। पत्यादीनाम् इति अत्र बहुवचनं वर्तते, ते एव इति बहुवचनं वर्तते। यतः ते शेषः तथैव ते उपादेयाः। यतः ते शेषाः तथैव ते उपादेयाः। अतः आत्मनः शेषतया पत्यादीनां प्रियत्वम् इत्युक्ते स्वशेषतया ते उपादेयाः स्युः। अथवा एवं स्वीकुर्मः, न पत्यादिशेषतया पत्यादीनां प्रियत्वम् एवं जायादीनाम् इति मास्तु। पत्यादिशेषतया पत्यादीनां प्रियत्वं नास्ति, आत्मनः शेषतया। आत्मशब्दस्य शुद्धात्मा इत्येव अर्थः। तस्य अर्थस्य किमर्थम् अन्यथा करणं? शुद्धात्मस्वरूपस्य शेषतया पत्यादीनां प्रियत्वम् इति भवता अर्थवर्णनं क्रियते चेत् तर्हि स्वशेषतया आत्मशेषतया ये प्रियाः भवन्ति पत्यादयः ते उपादेयाः स्युः। प्रियभूताः ये पत्यादयः ते उपादेयाः। ते तु प्रियाः भवन्ति किल, आत्मनः शेषतया प्रियाः भवन्ति किल, अतः प्रियभूताः ते एव उपादेयाः स्युः। अत्र तु विशेषांशः कोऽपि नास्ति। प्रिययुक्तं रूपं कथम् अन्वेष्टव्यं स्यात् पूर्वमुक्तम्। सः एकः दोषः। तर्हि प्रियस्वरूपम् अन्वेष्टव्यं स्यात् इति अपरः दोषः उच्यते। तर्हि कानुपत्तिः इति चेत् श्रुतप्रकाशिकायाम् उक्तं सर्वार्थत्यागपूर्वकं किल। सा आगत्य अत्र पृष्टवती, सर्वार्थत्यागपूर्वकम् आत्मनः द्रष्टव्यत्वं किल अत्र वक्तव्यं वर्तते। तर्हि ते एव उपादेयाः स्युः इति। प्रियस्वरूपाः एव उपादेयाः इत्युक्तौ एते तु संसारिस्वरूपाः किल, तेषाम् उपादेयत्वं कथं भवति इति प्रश्नः। अनन्तरम् उच्यते आत्मवस्तुकामाय सर्वं प्रियं भवति इत्यस्य परेण आत्मावारे द्रष्टव्य इत्यनेन अन्वयः यदि स्वीक्रियते तर्हि वाक्यभेदस्य। यदि अन्वयः स्वीक्रियते तर्हि अस्मदुक्तार्थः एव भवति। वाक्यभेदः स्वीक्रियताम्। वाक्यभेदस्तु वेदे जघन्यः। वाक्यभेदः किमर्थं वाक्यभेदः स्वीक्रियताम् इति चेत् किमपि प्रयोजनं नास्ति। यदि वाक्यभेदः स्वीक्रियते आत्मावारे द्रष्टव्य श्रोतव्य मन्तव्यः इत्यत्र आत्मशब्देन परमात्मा आत्मशब्देन परमात्मा उच्यते। तत्र आत्मशब्देन एवम् उच्यताम्।
अत्र तावत् पत्यादयः एव उच्यन्ते। अनन्तरम् आत्मावारे द्रष्टव्यः इत्यत्र आत्मशब्देन शुद्धात्मस्वरूपम् उच्यते इति चेत् तेन किं प्रयोजनं? तर्हि तु पूर्ववाक्यं सर्वम् अनर्थकं भवति। उभयोः एकवाक्यता यदि स्वीक्रियते तर्हि परमात्मपरत्वमेव भवति इत्यर्थः। अतः पत्यादि सर्वं प्रियं परित्यज्य आत्मनैव अन्वेष्टव्यत्वं यथा प्रतीयते तथा वाक्यार्थो वर्णनीयः। पत्यादि सर्वं प्रियं परित्यज्य आत्मनः अन्वेष्टव्यत्वं यथा प्रतीयेत तथा वाक्यार्थवर्णनं कर्तव्यं। वदति सोऽयमुच्यते अमृतत्वस्य तु नाशास्ति वित्तेन इति वित्तादीनां नित्यनिर्दोष निरतिशय आनन्दरूप अमृतत्वप्राप्ति अनुपायता उक्ता। नित्य निर्दोष निरतिशय आनन्दरूप अमृतत्वम्। अमृतत्वशब्दस्य एतावान् अर्थः वर्णितः। निरतिशय आनन्दः अमृतत्वम्। निर्दोषः आनन्दः अमृतत्वम्। नित्यः आनन्दः अमृतत्वम्। नित्य निर्दोष निरतिशय आनन्दरूप अमृतत्व प्राप्तिं प्रति दुःख असंभिन्नम्। तत्र वस्तुतः दुःख निरतिशय आनन्द इति कथनेनैव दुःख असंभिन्नत्वं लब्धम्। निरतिशय आनन्दत्वम् इत्युच्यते तर्हि दुःखसम्भेदस्य प्रसक्तिर्नास्ति। निरतिशय आनन्दः तादृशः एव, तथापि उपवादनार्थम् उच्यते। नित्य निर्दोष निरतिशय आनन्द रूप अमृतत्व प्राप्तिं प्रति वित्तादीकं न उपायः इत्युक्तम्। वित्त पुत्र पति जायादीनां सातिशय दुःखमिश्चर कादाचित् प्रियत्वं यद् अनुभूयमानं वर्तते लोके तच्च अनुभूयमानं प्रियत्वं न पत्यादि स्वरूप प्रयुक्तम् अपि तु निरतिशय आनंद स्वभाव परमात्म प्रयुक्तम्। पत्यादि स्वरूप प्रयुक्तम् इदम् आनन्दत्वम्। तत्र प्रियत्वं नाम अनुकूलत्वम्। प्रियमेव हि अनुकूलम् आनन्द इत्युच्यते, सुखमेव हि अनुकूलम् आनन्द इत्युच्यते इति। अत्र अथवा प्रियत्वं नाम प्रीतिविषयत्वम् इत्येव उच्यताम्। अत्र एतेषु प्रीतिविषयत्वं वित्तादीनां प्रीतिविषयत्वं तावत् पत्यादिस्वरूपप्रयुक्तं नास्ति, तर्हि परमात्मप्रयुक्तम्। अतः एव स्वयं निरतिशयानन्दस्थम् अन्येषां प्रियत्वलेशास्पदम् आपादयति स परमात्मैव द्रष्टव्यः इत्युच्यते। कश्चित् निरतिशय आनन्दस्वरूपः वर्तते, अन्येषां प्रियत्वलेशम् आपादयति। कश्चित् महान् प्रभुः वर्तते, कोट्यधिपतिः वर्तते, सः अन्येषामपि कृते किञ्चित् धनं ददाति, अन्यानपि किञ्चित् धनित्वम् आपादयति। तद्वत् अतः एव स्वयं निरतिशय आनन्दस्थम् अन्येषामपि प्रियत्वलेशास्पदत्वम् आपादयति स परमात्मैव द्रष्टव्यः। तदेव अर्थः। नवारे प्रत्युत्कामाय मतिप्रियो भवति न हि पति जाया पुत्र वित्तादयः मत्प्रयोजनाय अहमस्य प्रियस्यामिति सुसंकल्पात् प्रियाः भवन्ति। तत्र भाष्ये इष्ट संपत्तये इत्युक्तम्। उपनिषद् भाष्यकारेण कामशब्दस्य संकल्पः इत्यर्थवर्णनं कृतम्। उभयमपि युक्तमेव, यतः तत्र इष्टसम्पत्तये इति स्वयं भाष्यकारेण भाषितम्। अत्र भाष्यकारेण तदेव मत्प्रयोजनाय अहम् अस्य प्रियस्याम् इति संकल्पात् प्रियाः न भवन्ति पतिजायादयः, अपि तु आत्मनः कामाय परमात्मनः स्वाराधक प्रिय प्रतिलम्बनरूप इष्टनिर्वृत्तये। स्वाराधकः यः तस्य यत् प्रियम् इष्टं तत् प्रतिलम्बन रूप इष्टनिर्वृत्तये तत्प्राप्त्यर्थम्। इष्टनिर्वृत्त परमात्मनः स्वाराधक प्रिय प्रतिलम्बन रूप प्रतिलम्बनम् प्रापणम्। तस्य किं परमात्मा हि कर्मभिः आराधितः तत्तत्कर्मानुगुणं नियत देश काल स्वरूप परिमाणम् आराधकानां तत्तद्वस्तुगतं प्रियत्वम् आपादयति
एष केवानन्दयाति ज्ञायते वा? परमात्मा किं करोति? कर्मभिः आराधितः सः तत्तत् कर्मानुगुणं प्रतिनियत देश काल स्वरूप परिमाणं, प्रतिनियत देशं प्रतिनियत कालं स्वरूप प्रतिनियत स्वरूप परिमाणं कालदेशानुगुणं स्वरूप परिमाणं भवति प्रियत्वं तत्तद् आराधकानां तत्तद् वस्तुगतं प्रियत्वम् आपादयति। स्वाराधक प्रिय प्रतिलंभ रूप इष्ट निवृत्ति। प्रतिलंभनं नाम स्थापनं। प्रतिलंभनं परमात्मनः इष्टं। न तु तत्तद् वस्तुस्वरूपेण प्रियम् अप्रियं वा प्रियत्वम् आपादयति इत्युक्तौ इदं वस्तु स्वरूपतः प्रियं वा अप्रियं वा न भवति। यथोक्तं तदेव प्रीतये भूत्वा पुनर्दुःखाय कल्पते, पुनर्दुःखाय जायते। तदेव कोपायतः प्रसादाय जायते। तस्मात् दुःखात्मकं नास्ति न च किञ्चित् सुखात्मकम् इति। एकमेव वस्तु प्रीतये भूत्वा पुनर्दुःखाय जायते। कश्चित् गृहस्थः वर्तते, तस्य पुत्री वर्तते, प्रातः प्रीतये भवति, मध्याह्ने दुःखाय भवति, तदेव कोपाय भवति, पुनः प्रसादाय जायते। लोके दुःखात्मकं किञ्चित् वस्तु नास्ति, सुखात्मकं किञ्चित् वस्तु नास्ति। वस्तुषु प्रियत्वम् अप्रियत्वं वा स्वाभाविकं किमपि नास्ति। तत् परमात्माधीनम्। इदं पूर्वमेपि तत्र उक्तमेव अस्ति भाष्यकृता। पित्तोपहतस्य क्षीरमेव इति दृष्टान्तः उच्यते सर्वदा।